श्री हनुमत्सहस्रनाम स्तोत्रम ध्यानम अतुलितबलधामं हेमशैलाभदेहं धनुजवनकृशानुं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। ॐ हं हनुमते नमः। ध्यानं समर्पयामि। श्रीरामचंद्र उवाच हनुमान् श्रीप्रदो वायुपुत्रो रुद्रो नघोजरः अमृत्युर्वीरवीरश्च ग्रामवासो जनाश्रयः धनदो निर्गुणो कायो वीरो निधिपतिर्मुनिः पिङ्गाक्षो वरदो वाग्मी सीताशोकविनाशनः शिवः सर्वः परो व्यक्तो व्यक्ताव्यक्तो रसाधरः पिङ्गकेशः पिङ्गरोमा श्रुतिगम्यः सनातनः अनादिर्भगवान् देवो विश्वहेतुर्निरामयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः भर्गो रामो रामभक्तः कल्याणप्रकृतिः स्थिरः विश्वम्भरो विश्वमूर्तिर्विश्वाकारोऽथ विश्वपः विश्वात्मा विश्वसेव्योऽथ विश्वो विश्वहरो रविः विश्वचेष्टो विश्वगम्यो विश्वधीयः कलाधरः प्लवङ्गमः कपिश्रेष्ठो ज्येष्ठो वैद्यो वनेचरः बालो वृद्धो युवा तत्त्वं तत्त्वगम्यः सखाह्यजः अञ्जनासूनुरव्यग्रो ग्रामख्यातो धराधरः भूर्भुवः स्वरमहर्लोको जनलोकस्तपोव्ययः सत्यमोङ्कारगम्यश्च प्रणवो व्यापको मलः शिवधर्मप्रतिष्ठाता रामेष्टः फाल्गुनप्रियः गोष्पदीकृतवारीशः पूर्णकामो धरापतिः रक्षोघ्नः पुण्डरीकाक्षः शरणागतवत्सलः जानकी प्राणदाता च रक्षः प्राणापहारकः पूर्णः सत्यः पीतवासा दिवाकरसमप्रभः देवोद्यानविहारी च देवता भयभञ्जनः भक्तोदयो भक्तलब्धो भक्तपालनतत्परः द्रोणहर्ता शक्तिनेता शक्तिराक्षसमारकः अक्षघ्नो रामदूतश्च शाकिनी जीवहारकः बुभुकारहतारातिर्गर्वपर्वतमर्दनः हतुस्त्वहेतुः प्रांशुश्च विश्वभर्ता जगद्गुरुः जगन्नेता जगन्नाथो जगदीशो जनेश्वरः जगद्धितो हरिः श्रीशो गरुडस्मयभञ्जनः पार्थध्वजो वायुपुत्रो मितपुच्छो मितविक्रमः ब्रह्मपुच्छः परब्रह्म पुच्छो रामेष्टकारकः सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः कल्पस्थायी चिरञ्जीवी तपनश्च सदाशिवः सन्नतः सद्भक्तिर्भुक्तिमुक्तिदः कीर्तिदायकः कीर्तिः कीर्तिप्रदश्चैव समुद्रः श्रीप्रदः शिवः भक्तोदयो भक्तगम्यो भक्तभाग्यप्रदायकः उदधीक्रमणो देवः संसारभयनाशनः वार्धिबन्धकृतविश्वजेता विश्वप्रतिष्ठितः लङ्कारिः कालपुरुषो लङ्केशगृहभञ्जनः भूतावासो वासुदेवो वसुस्त्रिभुवनेश्वरः श्रीरामरूपः कृष्णस्तु लङ्काप्रासादभञ्जकः कृष्णः कृष्णस्तुतः शान्तः शान्तिदो विश्वपावनः विश्वभोक्ताथमारघ्नो ब्रह्मचारी जितेन्द्रियः ऊर्ध्वगो लाङ्गुलीमाली लाङ्गूलाहतराक्षसः समीरतनुजो वीरो वीरतारो जयप्रदः जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः पुण्यकीर्तिः पुण्यगतिर्जगत्पावनपावनः देवेशो जितमारोथ रामभक्तिविधायकः ध्याता ध्येयो लयः साक्षी चेता चैतन्यविग्रह ज्ञानदः प्राणदः प्राणो जगत्प्राणः समीरणः
विभीषणप्रियः शूरः पिप्पलाश्रयसिद्धिदः सिद्धः सिद्धाश्रयः कालो महोक्षः कालजान्तकः लङ्केशनिधनस्थायी लङ्कादाहक ईश्वरः चन्द्रसूर्याग्निनेत्रस्य कालाग्निप्रलयान्तकः कपिलः कपिशः पुण्य राशिर्द्वादशराशिगः सर्वाश्रयो प्रमेयात्मा रेवत्यादिनिवारकः लक्ष्मणप्राणदाता च सीताजीवनहेतुकः रामधेयो हृषीकेशो विष्णुभक्तो जटिबली देवारिदर्पः होता धाता कर्ता जगत्प्रभुः नगरग्रामपालश्च शुद्धो बुद्धो निरत्रपः निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः हनुमाश्च दुराराध्यस्तपः साध्यो महेश्वरः जानकी धनशोकोत्थ तपहर्ता परात्परः वाङ्मयः सदसद्रूपः कारणं प्रकृतेः परः भाग्यदो निर्मलो नेता पुच्छलङ्काविदाहकः पुच्छबध्य यातु धानो यातु धानरिपुप्रियः छायापहारी भूतेषु लोकेशः सद्गतिप्रदः प्लवङ्गमेश्वरः क्रोधः क्रोधसंरक्तलोचनः सौम्यो गुरुः काव्यकर्ता भक्तानां च वरप्रदः भक्तानुकम्पी विश्वेशः पुरुहूतः पुरन्दरः क्रोधहर्ता तमोहर्ता भक्ताभयवरप्रदः अग्निर्विभावसुरभास्वान् यमो निर्ऋतिरेव च वरुणो वायुगतिमान् वायुः कौबेर ईश्वरः रविश्चन्द्रः कुजः सौम्यो गुरुः काव्यः शनैश्चरः राहुः केतुर्मरुद्धोता दाता हर्ता समीरजः मशकीकृतदेवारी दैत्यारिर्मधुसूदनः कामः कपिः कामपालः कपिलो विश्वजीवनः भागीरथी पदाम्भोजः सेतुबन्धविशारदः स्वाहा स्वधा हविः कव्यं हव्यवाहक प्रकाशकः स्वप्रकाशो महावीरो लघुरूर्जितविक्रमः उड्डीनोड्डीनगतिमान् सद्गतिः पुरुषोत्तमः जगतात्मा जगद्योनिर्जगदन्तो ह्यनन्तकः विपाम्पा निष्कलङ्कोऽथ महान् महदहङ्कृतिः खं वायुः पृथिवी चापो वह्निर्दिक्पाल एव च क्षेत्रज्ञः क्षेत्रहर्ता च पल्वलीकृतसागरः हिरण्मयः पुराणश्च खेचरो भूचरो मरः हिरण्यगर्भः सूत्रात्मा राजराजो विशाम्पतिः वेदान्तवेद्य उद्गीतो वेदवेदाङ्गपारगः प्रतिग्रामस्थितिः सद्यः स्फूर्तिदाता गुणाकरः नक्षत्रमाली भूतात्मा सुरभिः कल्पपादपः चिन्तामणिर्गुणनिधिः प्रजाधारो ह्यनुत्तमः पुण्यश्लोकः पुरारातिर्ज्योतिष्मान् शर्वरीपतिः किल्किलारावसन्त्रस्त भूतप्रेतपिशाचकः ऋणत्रयहरः सूक्ष्मः स्थूलः सर्वगतिः पुमान् अपस्मारहरः स्मरता श्रुतिर्गाथा स्मृतिर्मनः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं यतीश्वरः नादरूपः परं ब्रह्म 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 पुरातनः एको नेको जनः शुक्लः स्वयं ज्योतिरनाकुलः ज्योतिर्ज्योतिर्नादिश्च सात्विको राजसस्तमः तमोहर्ता निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत्कर्मो बृहद्यशाः बृहद्धनुर्बृहत्पादो बृहन्मूर्धा बृहस्वनः बृहत्कर्णो बृहन्नासो बृहद्बाहुर्बृहत्तनुः बृहज्जानुर्बृहत्कार्यो बृहत्पुच्छो बृहत्करः बृहद्भातिर्बृहत्सेव्यो बृहल्लोकफलप्रदः बृहच्छक्तिर्बृहद्वाञ्छा फलदो बृहदीश्वरः बृहल्लोकनुतो द्रष्टा विद्यादाता जगद्गुरो देवाचार्यः सत्यवादी ब्रह्मवादी कलाधरः सप्तपातालगामी च मलयाचलसंश्रयः उत्तराशास्थितिः श्रीदो दिव्यौषधिवशः खगः शाखामृगः कपीन्द्रोऽथ पुराणश्रुतिचञ्चुरः
चतुर्ब्राह्मणो योगी योगगम्यः परावरः अनादिनिधनो व्यासो वैकुण्ठः पृथिवीपतिः अपराजितो जितारातिः सदानन्दोदयायुतः गोपालो गोपतिर्गोप्ता कलिकालपराशरः मनोवेगी सदा योगी संसारभयनाशनः तत्त्वदाताथ तत्त्वज्ञस्तत्तवं तत्त्वप्रकाशकः शुद्धो बुद्धो नित्यमुक्तो भक्तराजो जयद्रथः प्रलयो मितामायश्च मायातीतो विपत्सरः मायाभर्जितरक्षाश्च मायानिर्मितविष्टपः मायाश्रयश्च निर्लेपो मायानिर्वर्तकः सुखं सुखी सुखप्रदो नागो महेशकृतसंस्तवः महेश्वरः सत्यसन्धः शरवः कलिपावनः सहस्रकन्धरवल विध्वंसनविचक्षणः सहस्रबाहुः सहजो द्विबाहुर्द्विभुजो मरः चतुर्भुजो दशभुजो हयग्रीवः खगाननः कपिवक्त्रः कपिपतिर्नरसिंहो महाद्युतिः भीषणो भावनो वन्द्यो वराहो वायुरूपधृक् लक्ष्मणप्राणदाता च पराजितदशाननः पारिजातनिवासी च वटुर्वचनकोविदः सुरसास्य विनिर्मुक्तः सिंहिकाप्राणहारकः लङ्कालङ्कारविध्वंसी वृषदंशकरूपधृक् रात्रिसञ्चारकुशलो रात्रिञ्चरगृहाग्निदः किङ्करान्तकरो जम्बो मालिहन्तोग्ररूपधृक् आकाशचारिहरिगो मेघनादरणोत्सुकः मेघगम्भीरनिनदो महारावणकुलान्तकः कालनेमिप्राणहारी मकरीशापमोक्षदः रसोरसज्ञः सम्मानो रूपं चक्षुः श्रुतिर्वचः घ्राणो गन्धः स्पर्शनं च स्पर्शोऽहङ्कारमानगः नेति नेतीति गम्यश्च वैकुण्ठभजनप्रियः गिरीशो गिरिजाकान्तो दुर्वासाः कविरङ्गिराः भृगुर्वसिष्ठश्च वनो नारदस्तुम्बरो मलः विश्वक्षेत्रो विश्वबीजो विश्वनेत्रश्च विश्वपः याजको यजमानश्च पावकः पितरस्तथा श्रद्धा बुद्धिः क्षमा तन्द्रा मन्त्रो मन्त्रयिता स्वरः राजेन्द्रो भूपति रुण्डमाली संसारसारथिः नित्यसम्पूर्णकामश्च भक्तकामदुगुत्तमः गणपः केशवो भ्राता पिता माता च मारुतिः सहस्रमूर्धानेकास्यः सहस्राक्षः सहस्रपात् कामजित् कामदहनः कामः कामफलप्रदः मुद्रापहारी रक्षोघ्नः क्षितिभारहरो बलः नखदंष्ट्रायुधो विष्णुर्भक्ताभयवरप्रदः दर्पः दर्पदो दंष्टा शतमूर्तिमान् महानिधिर्महाभागो महाभर्गो महर्धिदः महाकारो महायोगी महातेजा महाद्युतिः महासनो महानादो महामन्त्रो महामतिः महागमो महोदारो महादेवत्मको विभुः रौद्रकर्मा क्रूरकर्मा रत्ननाभः कृतागमः अम्भोधिलङ्कनः सिंहः सत्यधर्मप्रमोदनः जितामित्रो जयः सोमो विजयो वायुनन्दनः जीवदाता सहस्रांशुर्मुकुन्दो भूरिदक्षिणः सिद्धार्थः सिद्धिदः सिद्धः संकल्पः सिद्धिहेतुकः सप्तपातालचरणः सप्तर्षिगणवन्दितः सप्ताब्धिलङ्कनो वीरः सप्तद्वीपोरुमण्डलः सप्ताङ्गराज्यसुखदः सप्तमातृनिषेवितः सप्तस्वरलोकमुकुटः सप्तहोतास्वराश्रयः सप्तच्छन्दो निधि सप्तच्छन्दः सप्तजनाश्रयः सप्तसामोपगीतश्च सप्तपातालसंशयः मेघादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः सर्वरक्षाकरो गर्भदोषः पुत्रपौत्रदः प्रतिवादी मुखस्तंभो रुष्टचित्तप्रसादतः पराभिचारशमनो दुःखः बन्धमोक्षदः नवद्वारपुराधारो नवद्वारनिकेतनः नरनारायणस्तुत्यो नवनाथमहेश्वरः
मेखली कवची खड्गी भ्राजिष्णुर्जिष्णुसारथिः बहुयोजनविस्तीर्ण पुच्छः पुच्छहतासुरः दुष्टग्रहनिहन्ता च पिशाचाग्रहघातकः बालग्रहविनाशी च धर्मनेता कृपाकरः उग्रकृत्यश्चोग्रवेग उग्रनेत्रः शतक्रतुः शतमन्युनुतः स्तुत्यः स्तुतिः स्तोता महाबलः समग्रगुणशाली च व्यग्रो रक्षो विनाशकः रक्षोऽग्निदाहो ब्रह्मेशः श्रीधरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टिनिवारकः मेघजीवनहेतुश्च मेघश्यामः परात्मकः समीरतनयो योद्धा नृत्यविद्याविशारदः अमोघो मोघदृष्टिश्च इष्टदोरिष्टनाशनः अर्थोऽनर्थोपहारी च समर्थो रामसेवकः अर्थिवन्द्यो सुरारातिः पुण्डरीकाक्ष आत्मभूः सङ्कर्षणो विशुद्धात्मा विद्याराशिः सुरेश्वरः अचलोद्धारको नित्यः सेतुकृद्रामसारथिः आनन्दः परमानन्दो मत्स्यः कूर्मो निराश्रयः वराहो नारसिंहश्च वामनो जमदग्निजः रामः कृष्णः शिवो बुद्धः कल्की रामाश्रयो हरिः नन्दी भृङ्गी च चण्डी च गणेशो गणसेवितः कर्माध्यक्षः सुराध्यक्षो विश्रामो जगतीपतिः जगन्नाथः कपीराश्च सर्वावासः सदाश्रयः सुग्रीवादिस्तुतो दान्तः सर्वकर्माप्लवङ्गमः नखदारितरक्षाश्च नखयुद्धविशारदः कुशलः सुधनः शेषो वासुकिस्तक्षकस्तथा स्वर्णवर्णो बलाढ्यश्च पुरुजेताघनाशनः कैवल्यरूपः कैवल्यो गरुडः पन्नगोरगः किल किल रावहतारातिर्गर्वपर्वतभेदनः किल किल रावहतारातिर्गर्वपर्वतभेदनः वज्रांगो वज्रदंष्ट्रश्च भक्तवज्रनिवारकः नखायुधो मणिग्रीवो ज्वालामाली च भास्करः प्रौढप्रतापस्तपनो भक्ततापनिवारकः शरणं जीवनं भोक्ता नानाचेष्टो ह्यचञ्चलः स्वतिमान स्वस्तिदो दुःखशातनः पवनात्मजः पावनः पवनः कान्तो भक्तागः सहनो बली मेघनादरिपुरमेघनाद संहत राक्षसः शरो शरो विनीतात्मा वानरेशः सतां गतिः श्रीकण्ठः शितिकण्ठश्च सहायः सहनायकः अस्थूलस्त्वनणुर्भर्गो दिव्यः संसृतिनाशनः अध्यात्मविद्यासारश्च ह्यध्यात्मकुशलः सुधिः अकल्मषः सत्यहेतुः सत्यदः सत्यगोचरः सत्यगर्भः सत्यरूपः सत्यः सत्यपराक्रमः अञ्जनाप्राणलिङ्गश्च वायुवंशोद्भवः शुभः भद्ररूपो रुद्ररूपः सुरूपश्चित्ररूपधृक् मैनाकवन्दितः सूक्ष्म दर्शनो विजयो जयः क्रानदिङ्मण्डलो रुद्रः प्रकटीकृतविक्रमः कम्बुकण्ठः प्रसन्नात्मा हृस्वनासो वृकोदरः लम्बौष्टः कुण्डली चित्रमाली योगविदाम्बरः विपश्चित्कविरानन्द विग्रहो नल्पशासनः फाल्गुनी सुनुरव्यग्रो योगात्मा योगतत्परः योगविद्योगकर्ता च योगयोनिर्दिगम्बरः अकारादिहकारान्त वर्णनिर्मितविग्रह उलोखलमोखः सिद्ध संस्तुतः प्रथमेश्वरः श्लिष्टजङ्गवः श्लिष्टजानुः श्लिष्टपाणिः शिखाधरः सुशर्मा मितशर्मा च नारायणपरायणः जिष्णुर्भविष्णुरोचिष्णुर्ग्रसिष्णुः स्थाणुरेव च हरिरुद्रानुसेकोऽथ कंपनो भूमिकम्पनः गुणप्रवाहः सूत्रात्मा वीतरागस्तुतिप्रियः नागकन्याभयध्वंसी रुक्मवर्णः कपालभृत् अनाकुलो भवोपायो नपायो वेदपारगः अक्षरः पुरुषो लोकनाथऋक्षप्रभुर्दृणः अष्टाङ्गयोगफलभुक् सत्यसङ्गः पुरुष्टुतः
शमशान स्थाननिलयः प्रेतविद्रावणक्षमः पञ्चाक्षरपरः पञ्चमात्रिको रञ्जनध्वजः योगिनी वृन्दवन्द्यश्रीः शत्रुघ्नोऽनन्तविक्रमः ब्रह्मचारीन्द्रियरिपुर्धृतदण्डो दशात्मकः अप्रपञ्चः सदाचारः शूरसेनाविदारकः वृद्धः प्रमोद आनन्दः सप्तद्वीपपतिन्धरः नवद्वारपुराधारः प्रत्यग्रह सामगायकः षट्चक्रधाम स्वरलोका भयकृन्मानदो मदः सर्ववश्यकरः शक्तिरनन्तोऽनन्तमङ्गलः अष्टमूर्तिर्नयोपेतो विरूपः सुरसुन्दरः धूमकेतुर्महाकेतुः सत्यकेतुर्महारथः नन्दिप्रियः स्वतन्त्रश्च मेखलीडमरुप्रियः लौहाङ्गः सर्वविद्धन्वे खण्डलः सर्व ईश्वरः फलभुक्फलहस्तश्च सर्वकर्मफलप्रदः धर्माध्यक्षो धर्मपालो धर्मो धर्मप्रदोऽर्थदः पञ्चविंशतितत्त्वज्ञस्तारको ब्रह्मतत्परः त्रिमार्गवसति भीमः सर्वदुःखनिबर्हणः ऊर्जस्वान्निष्कलः शूलो मौलिर्गर्जन्निशाचरः रक्ताम्बरधरो रक्तो रक्तमाल्यो विभूषणः वनमाली शुभांगश्च श्वेततः श्वेतांबरो युवा जयो जय परिवारः सहस्रवदनः कपिः शाकिनी डाकिनी यक्ष रक्षो भूतप्रभञ्जकः सद्यो जातः कामगतिर्ज्ञानमूर्तिर्यशस्करः शम्भुतेजाः सार्वभौमो विष्णुभक्तः पलवङ्गमः चतुर्नवतिमन्त्रज्ञः पौलस्त्यबलदर्पः सर्वलक्ष्मीप्रदः श्रीमानङ्गदप्रिय ईडितः स्मृतिबीजं सुरेशानः संसारभयनाशनः उत्तमः श्रीपरिवारः श्रितो रुद्रस्य कामधुक् श्रीमन्त्रमहार्णवे पूर्वखण्डे नवमतरङ्गे श्रीरामकृतं श्रीहनुमत्सहस्रनामस्तोत्रं श्रीहनुमतेर्पणमस्तु। ॐ हं हनुमते नमः।